विश्वामित्रयो समयः प्रथमः क्रमाङ्कः समुं प्रारम्भः जातः शोभनं भ्राता शोभनं राज्यगुरुमः भ्राता क्षेपणार्थं समागतः प्रथमः अतः वयं सर्वे चिन्तयामः अस्माकं विजयं भविष्यति कारणकम् अत्र पक्षतः वयमेव क्रीडाङ्गणे समुपस्थिताः अस्माकं महत् सौभाग्यम् अस्ति कि वयं सर्वे धौतवस्त्रं धृत्वा क्रीडाङ्गणे समुपस्थिताः अस्माकं विजयं तु विजयं निश्चितं भविष्यति विश्वामित्रयो समयः प्रथमः क्रमाङ्कः समुं प्रारम्भः जातः शोभनं भ्राता शोभनं राज्यगुरुमः भ्राता क्षेपणार्थं समागतः प्रथमः पूर्वतः पक्षतः धवल महाभागः अपि सुन्दरं क्रीडा खेलति भारतस्य द्वे प्रतिष्ठे संस्कृतं संस्कृतिश्च एने वधारवा माटे आ पर अमे बधाय परिश्रम रत छीए अने संस्कृतमां अमे कॉमेंट्री करी अने बधा खेलाड़ियों उत्साहवर्धन करीए छीए આ ટુર્નામેન્ટનું